श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्याद्वृतवक्त्राद्या पारिषद्याः परः सदा विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सदतोत्थितः। त्वमेव चारयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यस्य यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेत् चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ॐ विष्णुर्विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतादिनिधिर्व्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुषराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो मरप्रभुः
विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरु ध्रुवः अग्राह्या शाश्वता कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रिक्कबुद्धामा पवित्रं मंगलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरे विक्रमे धनवे मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वा विश्वनेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्युतः वृषा कबीरमेयात्मा सर्वयोग विनिश्रितः वसुर्वसुमनः सत्य समात्मा संमितः समः अमोघः पुंडरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वह्वुर्विश्वयोनिषु जस्रवाः अमृतः श्वासदास्ताणुर्वरारोहो महातपा स्वर्गः सर्वविद्भानुर्भिक्षक्षेणो जनार्दनः वेदो विद्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्दृष्टा चतुर्भुजः भ्राजश्रुर्भोजनं भोक्ता सहस्रजगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुरमोघः सुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगे वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्रेश्य वपुः श्रीमान् मेयात्मा महादिधृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्बतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभासुतमा पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्त्रश्रुतात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रम निमिषो निमिषसहस्रग्वे वाचस्पतिरुधारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संप्रवर्धनः अह संवर्धको वह्निरलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्छुषिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधनः वृषाहि वृषभो विष्णुर्विश्वपरवा विशोदरः वर्धनो वर्धमानस्य विविक्ता सुधिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिविभिष्टः प्रकाशनः ओजस्तेजोधिरधर प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रान्दुभास्कराद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्ता कामा कामप्रदा प्रभुः युगादि कृद्युगावर्तो नैकमायो महासना अदृश्यो व्यक्तरूपस्य सहस्रजिन्द्रन्तजेत् इष्टो विशिष्टा शिष्टेष्टा शिखण्डेन हसोवृषः क्रोधः क्रोधिकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिर्धिष्ठानप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवो पुरन्दर अशोकस्तारणस्तारा शूरः सौर्यजनेश्वर अनुकूल सदावर्त पद्मी पद्मनिभीक्षण पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्धिरिद्धो वृद्धात्मा महोक्षो गरुडध्वज
अतुलः सर्वो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितुर्मार्गुर्हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्मितासनः उद्भवः शोभणा देव श्रीगर्भः परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह व्यवस्यायो व्यवस्थान स्थानदः स्थानदो ध्रुवः परद्धि परमस्पष्टा पुष्टा पुष्टा सुभीक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वृष्टास्ताविष्टो भूर्धर्मयुपो महानख नक्षत्र नैर्नक्षत्रे समस्सामा समेहरा यज्ञ यज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखदः सुरहेत् मनोहरो जितिक्रोधो वीरबाहुर्मिदारणा स्वापनः स्वपसो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वर धर्मगुप्त धर्मे सद सद सरमक्षरम् अभिज्ञाता सहस्रान्तुर्विधाता कृतलक्षणः गभस्तनेमि सस्त्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवीभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूद्भुक्ता कवीन्द्रो भूरिदक्षिणा सोमपो मृतपः सोमा पुरजित् पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुंदो मित विक्रमः आनंदो नंदनो नंदा सतधर्माप्तिर्विक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगाकृतानकृत् महावराहो गोविंदः सुषेणः कनकांगदे गुह्यो कवीरो गहनो गुप्तश्चक्रगदाधर वेदासांगोजितः कृष्णो दृढ़ः संकर्षणोच्युता वर्णो वारणो वृक्षा पुष्पराक्षो महावना भगवान् भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहस्रगतिसत्तमा सुंधवा खंड परशुरधारणो दर्णप्रदः दिवस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणां भेषसां भृशाक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणाम् शुभांगः शान्तिदा सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमतांबरः श्रीदः श्रीसा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वंगा सदानंदो नंदिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कृति छिन्न संशयः उदीर्णः सर्वतच्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिस्सामार्चितः कुंभ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितिविक्रमा कालनेमि निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशया हरिः कामदेवा कामपाला कामी कांता कृतागमः अनेदेश बपू विष्णुर्वीरो नंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः
महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तब्धः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्णेता पुण्या पुण्यकृतिरनामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूता वासु वासुदेवः सर्वासु निलयो नलः धर्मः धर्मदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरप्यक्तः सदमूर्तिः सताननः एको नैकः स्तवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगस्सन्दनागदे वीरः विषमाशून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैगसंग्रो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविदेकवात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः सौभांगो लोकसारंगा सुतान्तुस्तान्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्नाभा सुलोचनः अर्गोवादसनः श्रृंगे जयन्ते सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महाहृदो महाघर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा पर्जन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञो सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित् शत्रुतापनः नग्रोधोदुम्बरो अश्वश्चारुणान्निशूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनुघोचिन्तो भयकृत् भयनाशना अणुबृहत्कृशः स्थूलो गुणभिर्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगे योगे सा सर्वकामदः आश्रमः श्रवणः सामः सुवर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयतादनः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्तवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्हुरः प्रियकृत् प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्या सविता रविलोचनः अनंतो हुद्भुद्भोक्ता सुगदो नैगदोग्रजः अनिवृष्णा सदामर्षे लोकधिष्ठानमद्भुतः सनात् सनातनतमः कविरा कविरप्यय स्वस्तिदः स्वस्तिके स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्र विक्रम्यूर्जित शासनः सप्तातिकः सप्तसः शिशिरः सरवरेकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरो पूरन्तजितमन्नुभयार्पः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वा सत्पथाचारा प्राणदः प्रणवः प्रणा प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तनुस्तारा सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहना यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग्यज्ञ साधनः यज्ञान्तकृत यज्ञुह्या मन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः
देवकी नंदनः सृष्टा सिदिशा पापनाशना शंखभृन्दन्नके चक्रे सारंगधनवा गदाधरः रथांगपाणिरक्षोभ्यः सरप्रहणायुधा ओं नमः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम् य इदं शृणुयात् नित्यं यश्चा प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सुमुनिः च मानवः। वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात् कामानमाप्नुयात् कामे प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नोत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्वितीयमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येद बन्धनात् भयान् मुच्येद भेतस्तु मुच्येतापन्न आपदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां नाशो विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शांति श्री धृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्योः चन्द्रार्क नक्षत्राखं दिशो भूर्महो दधिः वासुदेवस्य वीरेण विवृतानि महात्मना ससुरासुर गन्धर्वं शैरूक्षागराक्षसं जगद्वशे वर्तेदं कृष्णस्य चराचरम् इंद्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारा प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युता ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुमहद्भूतान् पृथक् भूतान्यकेकशः स्त्रीन् लोकान् व्याप्त भूतात्मा भुङ्क्ते विश्वभुव्ययः इवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषा श्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ते ये पुषराक्षं न ते यान्ति पराभवम् ॐ तत्सत् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्याद्वृतवक्त्राद्या पारिषद्याः परः सदा विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे वैशम्पायनवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर्वाच
किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सदतोत्थितः त्वमेव चारयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये ओम विष्णुर्विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतादिनिधिर्व्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुषराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः अग्राह्या शाश्वता कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रिक्कबुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरे विक्रमे धनवे मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वा विश्वनेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कबीरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्य समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वह्वुर्विश्वयोनिषु जस्रवाः अमृतः श्वासदास्ताणुर्वरारोहो महातपः स्वर्गः सर्वविद्भानुर्भिक्षक्षेणो जनार्दनः वेदो विद्विद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहस्रजगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुरमोघः सुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्रेश्य वपुः श्रीमान् मेयात्मा महादिधृक्
महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभासुतमा पद्मनाभ प्रजापतिः अमृत्युः सर्वदिक्सिंह संधाता संधिमा स्थिरः अजो दुर्मर्षणः शास्त्रविश्रुतात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रम निमिषो निमिषसहस्रग्वे वाचस्पतिरुधारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संप्रवर्धनः आह संवर्धको वह निरलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्छुषिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधनः वृषाहि वृषभो विष्णुर्विश्वपरमा विशोदरः वर्धनो वर्धमानस्य विविक्ता सुदिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिविविष्टः प्रकाशनः ओजस्तेजोधिधर प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रान्दुभास्कराद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्ता कामा कामप्रद प्रभुः युगादि कृद्युगावर्तो नैकमायो महासना अदृश्यो व्यक्तरूपस्य सहस्रजिन्द्रन्तजेत् इष्टो विशिष्टा शिष्टेष्टा शिखिण्डेन हसोवृषः क्रोधः क्रोधिकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिर्धिष्ठानप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवो पुरन्दर अशोकस्तारणस्तारा शूरः सौर्यजनेश्वर अनुकूल सदावर्त पद्मी पद्मनिभीक्षण पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महऋद्धिरिद्धो वृद्धात्मा महोक्षो गरुडध्वज अतुलः सर्वो भीमा समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितर्मार्गुर्हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्मितासनः उद्भवः शोभणा देवा श्रीगर्भः परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो व्यवस्थान स्थानदः स्थानदो ध्रुवः परद्धि परमस्पष्टा पुष्टा पुष्टा सुभीक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वृष्टास्ताविष्टो भूर्धर्मयुपो महानख नक्षत्र नक्षत्रे समसामा समेहर यज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखदः सुरहेत् मनोहरो जितिक्रोधो वीरबाहुर्मिदारण स्वापनः स्वपसो वापि नैकात्मा नैक कर्मकृत् वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वर धर्मगुप्त धर्मे सद सद सरमक्षरम् अभिज्ञाता सहस्रान्तुर्विधाता कृतलक्षणः गभस्तनेमि सस्त्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवीभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः
शरीरभूधृद्भोक्ता कवीन्द्रो भूरिदक्षिणा सोमपो मृतपः सोमा पुरजित् पुरुषोत्तमः विनियोजयः सत्तसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुंदो मित विक्रमः आनंदो नंदनो नंदा सतधर्माप्तिर्विक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगाकृतानकृत महावराहो गोविंदः सुषेणः कनकांगदे गुह्यो कबीरो गहनो गुप्तश्चक्रगदाधर वेदासांगोजितः कृष्णो दृढ़ः संकर्षणोच्युता वर्णो वारणो वृक्षा पुष्पराक्षो महावना भगवान भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहस्रगति सत्तमा सुंधवा खंड परशुरधारणो दर्णप्रदः दिवस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणां भेषजं भृशात् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शान्तिदा सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांबरः श्रीदः श्रीसा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वंगा सदानंदो नंदिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कृति छिन्न संशयः उदीर्णः सर्वतच्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिस्सामार्चितः कुंभ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रम कालनेमी निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशया हरिः कामदेवा कामपाला कामी कांता कृतागमः अनेदेश बपु विष्णुर्वीरो नंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तब्धः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारण प्रियः पूर्णः पूर्णेता पुण्य पुण्यकृतिरनामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमना हविः सद्गतिः सत्कीर्तिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूता वासु वासुदेवः सर्वासु निलयो नलः धर्मः धर्मदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरप्यक्तः सदमूर्तिः सताननः एको नैकः स्तवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनागदे वीरः विषमाशून्यो धृता श्रीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभितांबरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृंग्रो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविदेकवात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः सौभांगो लोकसारंगा सुतान्तुस्तान्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्नाभा सुलोचनः अर्गोवादसनः श्रृंगे जयन्ते सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महाघर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंदा पर्जन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञो सर्वतोमुखः
सुलभा सुब्रतः सिद्ध शत्रुजित् शत्रुतापनः नग्रोधोदुम्बरो अश्वश्चारुणानिसूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहन अमूर्तिरनुघोचिन्तो भयकृत् भयनाशन अणुबृहत्कृशः स्थूलो गुणभिर्निगुणो महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धनः भारभृत्कथितो योगी योगी सा सर्वकामदः आश्रमः श्रवणः सामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतादनः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्तवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्हुरः प्रियकृत् प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्भिभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनंतो हुद्भुद्भोक्ता सुगदो नैगदोग्रजः अनिवृष्णा सदामर्षे लोकधिष्ठानमद्भुतः सनात् सनातनतमः कविरा कविरप्यय स्वस्तिदः स्वस्तिके स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्र विक्रम्यूर्जित शासनः सप्तातिगः सप्तसः शिशिरः सरवरेकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरो पूरन्तजितमन्युभयार्पः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वा सत्पथाचारा प्राणदः प्रणवः प्रणा प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तनुस्तारा सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग्यज्ञ साधनः यज्ञान्तकृत यज्ञुह्या मन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः सृष्टा सिदिशा पापनाशना संघभृन्दन्नके चक्रे सारंगधनवा गदाधरः रथांगपाणिरक्षोभ्य सरप्रहणायुध ओं नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम् य इदं शृणुया नित्यं यश्चा प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सुमुन्निः च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः शाशूद्रा सुगमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात् कामानमाप्नुयात् कामे प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नोत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्वितीयमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येद बन्धनात् भयान् मुच्येद भेतस्तु मुच्येतापन्न आपदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां नाशु विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मसुख शान्ति श्री धृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्योः चन्द्रार्क नक्षत्र खन्दिशो भूर्महो दधिः
वासुदेवस्य वीरेण विवृतानि महात्मना ससुरासुरगन्धर्वं शैरूक्षागराक्षसं जगद्वशे वर्तेदं कृष्णस्य चराचरम् इंद्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युत ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुमहद्भूतां पृथक् भूतान्यकेकशः स्त्रीन् लोकान् व्याप्तभूतात्मा भुङ्क्ते विश्वभुव्ययः इवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषा श्रेयःप्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ते ये पुषराक्षं न ते यान्ति पराभवम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्याद्विरतवक्त्राद्या पारिषद्याः परः सदा विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे वैशम्पायनोवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सदतोत्थितः त्वमेव चारयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये ओम विष्णुर्विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः
नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतादिनिधिर्व्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुषराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः अग्राह्या शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रिक्कबुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरे विक्रमे धनवे मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वा विश्वनेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कबीरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वह्वुर्विश्वयोनिषु जस्रवाः अमृतः श्वासदास्ताणुर्वरारोहो महातपः स्वर्गः सर्वविद्भानुर्भिक्षक्षेणो जनार्दनः वेदो विद्विद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टा चतुर्भुजः भ्राजश्नुर्भोजनं भोक्ता सहस्रजगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुरमोघः सुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्रेश्य वपुः श्रीमान् मेयात्मा महादिधृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्बतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभासुतमा पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्त्रविश्रुतात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रग्वे वाचस्पतिरुधारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संप्रवर्धनः आह संवर्धको वह्निरलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधिक विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्छुषिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधनः वृषाहि वृषभो विष्णुर्विश्वपरवा विशोदरः वर्धनो वर्धमानश्च विविक्ता सुधिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिविविष्टः प्रकाशनः ओजस्तेजोधिधरा प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रान्दुभास्कराद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्ता कामा कामप्रदः प्रभुः युगादि कृद्युगावर्तो नैकमायो महासना अदृश्यो व्यक्तरूपस्य सहस्रजिन्द्रन्तजेत् इष्टो विशिष्टा श्रेष्ठेष्टा शिखिण्डेन हसो वृषः क्रोधः क्रोधिकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिर्धिष्ठानानुप्रमत्तः प्रतिष्ठितः
स्कंदः स्कंदरो दुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवो पुरंदर अशोकस्तारणस्तार सूरः सौर्यजनेश्वर अनुकूल सदावर्त पद्मी पद्मनिभीक्षण पद्मनाभोरविंदाक्ष पद्मगर्भ शरीरभृत् महऋद्धिरिद्धो वृद्धात्मा महोक्षो गरुड़ध्वज अतुलः सर्वो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितुर्मार्गुर्हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्मितासनः उद्भवः शोभणा देव श्रीगर्भः परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह व्यवस्यायो व्यवस्थान स्थानदः स्थानदो परद्धि परमस्पष्टा पुष्टा पुष्टा शुभेक्षण रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वृष्टास्ताविष्टो भूर्धर्मयुपो महानख नक्षत्र नक्षत्रे समस्सामा समेहर यज्ञ यज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखदः सुरहेत् मनोहरो जितिक्रोधो वीरबाहुर्मिदारण स्वापनः स्वपसो वापि नैकात्मा नैक कर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्म गुप्त धर के धर्मे सद सद सरमक्षरम् अभिज्ञाता सहस्रांतुर्विधाता कृतलक्षणः गभस्तनेमि सस्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवेभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूद्भोक्ता कवीन्द्रो भूरिदक्षिणा सोमपो मृतपः सोमा पुरजित् पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुंदो मित विक्रमः आनंदो नंदनो नंदा सतधर्माप्तिर्विक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगाकृतानकृत् महावराहो गोविंदः सुषेणः कनकांगदे गुह्यो कबीरो गहनो गुप्तश्चक्रगदाधर वेदासांगो जितः कृष्णो दृढः संकर्षणोच्युता वर्णो वारणो वृक्षा पुष्पराक्षो महावना भगवान् भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहस्रगतिसत्तमा सुंधवा खंड परशुरधारणो दर्णप्रदः दिवस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणां भेषजं भृशात् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शान्तिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांबरः श्रीदः श्रीसा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वंगा सदानंदो नंदिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कृति छिन्न संशयः उदीर्णः सर्वतच्चक्षुरनीशा शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिस्सामार्चितः कुंभ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रम कालनेमि निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशया हरिः कामदेवा कामपाला कामी कांता कृतागमः
अनेदेश बपु विष्णुर्वीरो नंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तब्धः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारण प्रियः पूर्णः पूर्णेता पुण्य पुण्यकृतिर्नामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूता वासु वासुदेवः सर्वासु निलयो नलः धर्मः धर्मदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरप्यक्तः सदमूर्तिः सताननः एकोनैकः स्तवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनागदे वीरः विषमाशून्यो धृता श्रीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकसंग्रो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविदेकवात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः सौभांगो लोकसारंगा सुतान्तुस्तान्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्नाभा सुलोचनः अर्गोवादसनः श्रृंगे जयन्ते सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महाघर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंदा पर्जन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञो सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित् शत्रुतापनः नग्रोधोदुम्बरो अश्वश्चारुणान्निशूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनुघोचिन्तो भयकृत् भयनाशना अणुबृहत्कृशः स्थूलो गुणभिर्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धरा भारभृत्कथितो योगे योगे सा सर्वकामदः आश्रमः श्रवणः सामः सुवर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयतादनः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्तवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्हुरः प्रियकृत् प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्भिभुः रविर्विरोचनः सूर्या सविता रविलोचनः अनंतो हुद्भुद्भोक्ता सुगदो नैगदोग्रजः अनिवृष्णा सदामर्षे लोकधिष्ठानमद्भुतः सनात् सनातनतमः कविरा कविरप्यया स्वस्तिदः स्वस्तिके स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्र विक्रम्यूर्जित शासनः सप्तातिगः सप्तसः शिशिरः सरवरेकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशना वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरो पूरन्तजितमन्भयार्पः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्धा सत्पथाचारा प्राणदः प्रणवः प्रणा प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तनुस्तारा सविता प्रपितामहः
यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग्यज्ञ साधनः यज्ञान्तकृत यज्ञुह्या मन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः सृष्टा सिदिशा पापनाशना संघवृन्दन्दके चक्रे सारंगधनवा गदाधरः रथांगपाणिरक्षोभ्य सरप्रहणायुध ओं नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम् य इदं शृणुया नित्यं यश्चा प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सुमुन्निः च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः शाशूद्रा सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्म अर्थार्थे चार्थमाप्नुयात् कामानमाप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजाम् भक्तिमान् यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रेयमाप्नोति श्रेयः प्राप्नोत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्वितीयमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येद बन्धनात् भयान् मुच्येद भेतस्तु मुच्येतापन्न आपदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां नाशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मसुख शान्ति श्री धृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्योः चन्द्रार्क नक्षत्र खन्दिशो भूर्महो दधिः वासुदेवस्य वीरेण विवृतानि महात्मना ससुरासुर गन्धर्वं शैरूक्षागराक्षसं जगद्वशे वर्तेदं कृष्णस्य चराचरम् इंद्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युत ऋषिः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुमहद्भूतां पृथक् भूतान्यकेकशः स्त्रीन् लोकान् व्याप्त भूतात्मा भुङ्क्ते विश्वभुव्ययः इवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषा श्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ते ये पुषराक्षं न ते यान्ति पराभवम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्याद्विरतवक्त्राद्या पारिषद्याः परः सदा विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे वैशम्पायनुवाच
श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सदतोत्थितः त्वमेव चारयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन् नित्यं सर्वदुःखातिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ॐ विष्णुर्विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतादिनिधिर्व्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुषराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः अग्राह्या शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रिक्कबुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरे विक्रमे धनवे मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वा विश्वनेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कबीरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वह्वुर्विश्वयोनिषु जस्रवाः अमृतः श्वासदास्ताणुर्वरारोहो महातपा स्वर्गः सर्वविद्भानुर्भिक्षक्षेणो जनार्दनः वेदो विद्विद्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहस्रजगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुरमोघः सुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगे वीरः माधवो मधुः
अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्रेश्य वपुः श्रीमान् मेयात्मा महादिधृक् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभासुतमा पद्मनाभ प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्त्रविश्रुतात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रम निमिषो निमिषसहस्रग्वे वाचस्पतिरुधारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संप्रवर्धनः अह संवर्धको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्छुषिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधनः वृषाहि वृषभो विष्णुर्विश्वपरमा विशोदरः वर्धनो वर्धमानस्य विविक्ता सुधिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिविष्टः प्रकाशनः ओजस्तेजोधिधर प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रान्दुभास्कराद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्ता कामा कामप्रद प्रभुः युगादि कृद्युगावर्तो नैकमायो महासना अदृश्यो व्यक्तरूपस्य सहस्रजिन्द्रन्तजेत् इष्टो विशिष्टा शिष्टेष्टा शिखिण्डेन सुवृषः क्रोधः क्रोधिकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिर्धिष्ठानप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवो पुरन्दर अशोकस्तारणस्तार शूरः सौर्यजनेश्वर अनुकूल सदावर्त पद्मी पद्मनिभीक्षण पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्धिरिद्धो वृद्धात्मा महोक्षो गरुडध्वज अतुलः सरभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितर्मार्गुर्हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्मितासनः उद्भवः शोभणा देवा श्रीगर्भः परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह व्यवस्यायो व्यवस्थान स्थानदः स्थानदो ध्रुवः परद्धि परमस्पष्टा पुष्टा पुष्टा सुभीक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वृष्टास्ताविष्टो भूर्धर्मयुपो महानखः नक्षत्र नक्षत्रे समसामा समेहर यज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखदः सुरहेत् मनोहरो जितिक्रोधो वीरबाहुर्मिदारण स्वापनः स्वपसो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुप्त धर्मे सद सद सरमक्षरम् अविज्ञाता सहस्रान्तुर्विधाता कृतलक्षणः
गभस्तनेमि सस्वस्थ सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूद्हृद्भोक्ता कवीन्द्रो भूरिदक्षिणा सोमपो मृतपः सोमा पुरजित् पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुंदो मिति विक्रमः आनंदो नंदनो नंदा सतधर्माप्तिर्विक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगाकृतानकृत महावराहो गोविंदः सुषेणः कनकांगदे गुह्यो गवीरो गहनो गुप्तश्चक्रगदाधर वेदासांगोजितः कृष्णो दृढः संकर्षणोच्युता वर्णो वारणो वृक्षा पुष्पराक्षो महावना भगवान भगहानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहस्रगति सत्तमा सुंधवा खंड परशुर धारणो दर्णप्रदः दिवस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणां भेषसां भृशाक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणाम् शुभांगः शान्तिदा सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकिच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांबरः श्रीदः श्रीसा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वंगा सदानंदो नंदिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कृति छिन्न संशयः उदीर्णः सर्वतच्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिस्सामार्चितः कुंभ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितिविक्रमा कालनेमि निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशया हरिः कामदेवा कामपाला कामी कांता कृतागमः अनेदेश बपु विष्णुर्वीरो नंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तब्धः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारण प्रियः पूर्णः पूर्णेता पुण्य पुण्यकृतिरनामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूता वासु वासुदेवः सर्वासु निलयो नलः धर्मः धर्मदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरप्यक्तः सदमूर्तिः सताननः एको नैकः स्तवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगस्सन्दनागदे वीरः विषमाशून्यो धृता श्रीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभितांबरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविदेकवात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः सौभांगो लोकसारंगा सुतान्तुस्तान्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्नाभा सुलोचनः अर्गोवादसनः श्रृंगे जयन्ते सर्वविजये सुवर्ण बिंदुरक्षोभ्यः सर्वभागेश्वरेश्वरः
महाहृदो महाघर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा पर्जन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञो सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित् शत्रुतापनः नग्रोधोदुम्बरो अश्वश्चारुणानिनिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनुघोचिन्तो भयकृत् भयनाशना अणुबृहत्कृशः स्थूलो गुणभिर्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगे योगे सा सर्वकामदः आश्रमः श्रमणः सामः सुवर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयतादनः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्तवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्हुरः प्रियकृत् प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुग्भिभुः रविर्विरोचनः सूर्या सविता रविलोचनः अनन्तो हुद्भुद्भोक्ता सुगदो नैगदोग्रजः अनिवृष्णा सदामर्षे लोकधिष्ठानमद्भुतः सनात् सनातनतमः कविरा कविरप्यया स्वस्तिदः स्वस्तिकिः स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्र विक्रम्यूर्जित शासनः सप्तातिगः सप्तसः शिशिरः सरवरेकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशना वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरो पूरन्तजितमन्युभयार्पः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वा सत्पथाचारा प्राणदः प्रणवः प्रणा प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तनुस्तारा सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहना यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग्यज्ञ साधनः यज्ञान्तकृत यज्ञुह्या मन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः सृष्टा सिदिशा पापनाशना शंखभृन्दन्नके चक्रे सारंगधनवा गदाधरः रथांगपाणिरक्षोभ्यः सरप्रहणायुध ओं नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम् य इदं शृणुया नित्यं यश्च प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सुमुन्निः च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धा शाशूद्रा सुगमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्म अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजाम् भक्तिमान् यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नोत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्वितीयमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येद बन्धनात् भयान् मुच्येद भीतस्तु मुच्येतापन्न आपदः दुर्गाणतिरत्यासु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां नाशु विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मसुख शान्ति श्री धृति स्मृति कीर्तिभिः
न क्रोधो न च वात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योः स चन्द्रार्कनक्षत्राखं दिशो भूर्महो दधिः वासुदेवस्य वीरेण विवृतानि महात्मना ससुरासुरगन्धर्वं सैरूक्षागराक्षसं जगद्वशे वर्तेदं कृष्णस्य चराचरम् इंद्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युत ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुमहद्भूतां पृथक् भूतान्यकेकशः स्त्रीन् लोकान् व्याप्तभूतात्मा भुङ्क्ते विश्वभुव्ययः इवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषा श्रेयः सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ते ये पुषराक्षं न ते यान्ति पराभवम् ॐ तत्सत्।